ீாதிதிரத்னம் ஸ்ரீஷேரிஜு சிதானிவா நசிம்ஹார மகாஸ்வீ விரச்சி சராலோகர்லம் விராகிலோக்கூஜித்துராசுரைர்னமஸ் ஜராபமத்தியுநகம் கிராகும்ரிம் ஜயந்தி யப்பதாச்சமா தம் கணாதிபம் கிருப்பய பயோனிம் गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करं करीन्द्रवक्रमानताधसङ्घवारनोद्यतं सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्ति निर्जिताब्बबन्धुबालसन्ततिं शुकादिमौनिवन्दितं गवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनम्रपं तये चकासतं चतुर्भुजैर्विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम् नराधिपत्वदायिकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजं कराम्भुजोल्लसत्कृणीं विकारशून्यमान हृदा सदा विभावितं मुदा नमामि विघ्नपं श्रमापनोदनक्षमं समाहितातरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपं प्रमादवादिपूजितं यमान्तकात्मसम्भवं क्षमादिषद्गुणप्रदं नमाम्यहं विभूतये गणाधिपस्य पञ्चकं नृणामभीष्टदायकं प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः भवन्ति ते विदां पुरः प्रगीतवैभवात् जवाच्चिरायुषुस्तिकश्रियः सुसूनवो न संशयः इति गणाधिपपञ्चरत्नम्